Your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. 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 ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे तथासुतं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्याम् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वरात् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदा यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलम् शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। यस्य भगवताख्या सर्वेषां भक्तिदा नृणां सेवकरुणा सिन्धुः
बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavatam Mahapuran session. We are in Canto 3, and we have seen first 16 chapters. Today we have to start with 17th chapter, but before that, we have to do the Parayana of 16th chapter. We'll do that and then proceed into chapter 17. ॐ अथ षोडशोऽध्यायः ब्रह्मोवाच इति तद्गृणतां तेषां मुनीनां योगधर्मिणां प्रतिनन्द्य जगादेदं विकुण्ठनिलयो विभुः। श्रीभगवानुवाच एतौ तौ पार्षदौ मह्यं जयो विजय एव च तदर्थीकृत्य मां यद्वः बह्वक्रातामतिक्रमम् यस्त्वेतयोर्धृतो दण्डः भवद्भिर्मामनुव्रतैः सेवानुमतोऽस्माभिः मुनयो देवहेलनात् तद्वः प्रसादयाम्यद्य ब्रह्मदैवं परं हि मे तद्धीत्यात्मकृतं मन्ये यत्स्वं पुंभिरसत्कृताः यन्नामानि च गृह्णाति लोको भृत्ये कृतागसि स्वसाधुमाधस्तत्कीर्ति हन्ति त्वचमिवामयः यस्यामृतामलयशश्रवणावगाहः सद्यः पुनाति जगदाश्वपचाद्विकुण्ठः सोऽहं भवद्भ्य उपलब्धसुतीर्थकीर्तिः छिन्द्यां स्वबाहुमपि वः प्रतिकूलवृत्तिम् यत्सेवयाचरणपद्मपवित्ररेणुं सद्यः क्षताखिलमलं प्रतिलब्धशीलम् न श्रीर्विरक्तमपि मां विजहाति यस्याः प्रेक्षालवार्थैतरे नियमान् वहन्ति नाहं तथाद्मिर्यजमानः नाहं तथाद्मियजमानः विर्विताने शोचद्घृतप्लुतमदन्हुतभुङ्मुखेन यद्ब्राह्मणस्य मुखतश्चरतोऽनुघासं तुष्टस्य मय्यवहितैर्निजकर्मपाकैः येषां बिभर्म्यहमखण्डविकुण्ठयोगमाया विभूतिरमलाङ्घ्रि रजः किरीटैः विप्रांस्तु को न विषहेत यदर्हणाम्भः सद्यः पुनाति सह चन्द्रललामलोकान् ये मे तनुर्द्विजवरां दुहत्तिर्मदीया भूतान्यलब्धशरणानि च भेदबुद्ध्या द्रक्ष्यन्त्यघक्षतदृशो ह्यन्यवत्स्तान् गृद्धारुषा मम कुशन्त्यधिदण्डनेतुः ये ब्राह्मणान् मयि धिया क्षिपतोर्चयन्तः
कुशधृदस्मितसुधोक्षितपद्मवक्त्राः वाण्यानुरागकलयात्मजवद्गृणन्तः सम्बोधयन्त्यहमिवाहमुपाहृतस्तैः तन्मे स्वभर्तुरवसायमलक्षमाणौ युष्मद्व्यतिक्रमगतिं प्रतिपद्य सद्यः भूयो ममान्तिकमितान्तदनुग्रहो मे यत्कल्पतामचिरतो भृतयोर्विवासः ब्रह्मोवाच अथ तस्योषतीं देवीं ऋषिकुल्यां सरस्वतीं नास्वाद्यमम्युदष्टानाम् तेषामात्माप्यतृप्यत सतीं व्यादाय शृण्वन्तः लघ्वीं गौहरां विगाह्यागाधगम्भीरां न विदुस्तच्चिकीर्षितम् ते योगमाययारब्धपारमेष्ठ्यमहोदयम् प्रोचु प्राञ्जलयो विप्राः प्रहृष्टाः शुभितत्वचः ऋषय ऊचुः न वयं भगवन् विद्मः तव देव चिकीर्षितम् कृतो मेऽनुग्रहश्चेति यदध्यक्षः प्रभाषसे ब्रह्मणस्य परं दैवं ब्राह्मणा किल ते प्रभो विप्राणां देवदेवानां भगवानात्मदैवतम् त्वत्तः सनातनो धर्मः रक्षते तनुभिस्तव धर्मस्य परमो गुह्यः निर्विकारो भवान्मतः तरन्ति हञ्जसा मृत्युं निवृत्ता यदनुग्रहात् योगिनः स भवान् किं स्वित् अनुगृह्येत यत्परैः यं वै विभूतिरुपयात्यनुवेलमम्यैः अर्थार्थिभिः स्वशिरसाधृतपादरेणुः धन्यार्पिताङ्घ्रितुलसीन वदामधाम्नः लोकं मधुव्रतपतेरिव कामयाना यस्तां विविक्तचरितैरनुवर्तमानां नात्याद्रियत् परमभागवतः प्रसङ्गः सत्त्वं द्विजानुपथ पुण्यरजः पुनीतः श्रीवत्सलक्ष्मकिमगाभगभाजनस्त्वम् धर्मस्य ते भगवतस्त्रियुगत्रिभिः स्वैः पद्भिश्चराचरमिदं द्विजदेवतार्थं नूनं भृतं तदभिघातिरजस्तमश्च सत्त्वेन नो वरदयातनुवानिरस्य न त्वं द्विजोत्तमकुलं यदिहात्मगोपं गोप्ता वृषस्वर्हणेन ससूनृतेन तर्ह्येव नङ्क्षति शिवस्तव देवपन्थाः लोको ग्रहीषदृषभस्य हि तत्प्रमाणम् तत्तेन भीष्टमिव सत्त्वनिधेर्विधत्सः क्षेमं जनाय निजशक्तिभिरुद्धृतारेः नैतावतात्रधिपतेर्बत विश्वभर्तुः तेजः क्षतन्त्ववनतस्य स ते विनोदः यं वानयोर्दममधीश भवान् विधत्ते वृत्तिं नु वा तदनु मन्महि निर्व्यलीकम् अस्मासु वाय उचितो ध्रियतां सदण्डः येनागसौ वयमयुङ्क्ष्महि किल्बिषेण श्रीभगवानुवाच एतौ सुरेतरगतिं प्रतिपद्य सद्यः संरम्भसंहृतसमाध्यनुबद्धयोगौ भूयः सकाशमुपयास्यत आशुयो वः शापो मयैव निमितस्तदवैत विप्राः ब्रह्मोवाच अथ ते मुनयो दृष्ट्वा नयनानन्दभाजनं वैकुण्ठं तदधिष्ठानं विकुण्ठं च स्वयं प्रभं भगवन्तं परिक्रम्य प्रणिपत्यानुमाम्य च
प्रतिजग्मुः प्रमुदिताः शंसन्तो वैष्णवीं श्रियम् भगवाननुगावाः यातं मा भैष्टमस्तुषं ब्रह्म तेजः समर्थोऽपि हन्तुं नेच्छेमतन्तु मे एतत् पुरैव निर्दिष्टं रमया कृद्भया यदा पुरापवारिता द्वारि विशन्ति मय्युपारते मयि संरम्भ योगेन निस्तीर्य ब्रह्महेलनम् प्रत्यक्ष्यतं निकाशं मे कालेनाल्पीयसा पुनः वास्थावादिश्य भगवान् विमानश्रेणिभूषणम् सर्वातिशयया लक्ष्म्या जुष्टं स्वं धिष्ण्यमाविशत् तौ तु गीर्वाणऋषभौ दुस्तराद्धरिलोकतः हतश्रियौ ब्रह्मशापात् अभूतां विगतस्मयौ तदा विकुण्ठधिषणात् तयोर्निपतमानयोः हाहाकारो महानासीत् विमानाग्र्येषु पुत्रकाः तावेव ह्यधुना प्राप्तौ पार्षदप्रवरो हरेः दितेर्जठरनिर्विष्टम् काश्यपं तेजोल्बणम् तयोरसुरयोरद्य तेजसा यमयोर्हिवः आक्षिप्तं तेज एतर्हि भगवांस्तद्विधित्सति विश्वस्य यस्थितिलयोद्भवहेतुराद्यः योगेश्वरैरतिदुरत्यययोगमायः चैमं विधास्यति स नो भगवांस्त्र्यधीशः तत्रास्मदीयविमृशेन कियानिहार्थः ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षोडशोऽध्यायः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते. With His immense Kripa, we have completed now the 16 chapters. Let's dive down to 17 chapter immediately. I guess all of you who are present would be chanting. I'll be calling out one by one. Let's start first with Rajama. We will have about 5 of you. And there are about 30 runs with us. So 6 verses per person. We'll do all with them. Let's start with you, Rajama. अथ सप्तदशोऽध्यायः मैत्रेय उवाच अथ सप्तदशोऽध्यायः मैत्रेय उवाच निशम्यात्मभुवा गीतम् निशम्यात्मभुवा गीतम् कारणं शङ्कयोज्झिताः कारणं शङ्कयोजिताः ततः सर्वे न्यवर्तन्तः ततः सर्वे न्यवर्तन्तः न्यवर्तन्ते sorry ततः न्यवर्तन्ते ते not तः ततः सर्वे न्यवर्तन्ते ततः सर्वे न्यवर्तन्ते त्रिदिवाय दिवौकसः त्रिदिवाय दिवौकसः दितिस्तु भर्तुरादेशात् ending ओके दितिस्तु भर्तुरादेशात् अपत्यपरिशङ्किनी अपत्यपरिशङ्किनी पूर्णे वर्षशते साध्वी पूर्णे वर्षशते साध्वी पुत्रौ प्रसुषुवे यमौ पुत्रौ प्रसुषुवे यमौ उत्पाता बहवस्तत्र उत्पाता बहवस्तत्र निपेतुर्जायमानयोः निपेतुर्जायमानयोः
दिवि भुव्यन्तरिक्षे च दिवि भुव्यन्तरिक्षे च लोकस्योरुभयावहाः लोकस्योरुभयावहाः सहाचला भुवश्चेलुः सहाचला भुवश्चेलुः दिशः सर्वा प्रज्वलुः दिशः सर्वाः प्रज्वलुः सोल्काश्चाशनयः पेतुः सोल्काश्चासनयः पेतुः केतवश्चार्तिहेतवः केतवश्चार्तिहेतवः ववौ वायुः सुदुस्पर्शः ववौ वायुः सुदुस्पर्शः उत्कारानीरयन्मुहुः फुत्कारानीरयन्मुहुः उन्मूलयन्नगपतीम् उन्मूलयन्नगपतीन् वात्यानीकोरजोध्वजः वात्यानीको रजोध्वजः उधस् हा हा उद्धसत्तडिदम्भो घटयानष्टभागणे whole thing one, no? या No, there is no gap, isn't नो it? नो गैप नो गैप नो गैप Okay. उद्धसत्तटिदम्भोध घटयानष्टभागणे व्योम्नि प्रविष्टतमसा व्योम्नि प्रविष्टतमसा तस्मव्यादृश्यते पदम् न स्मव्यादृश्यते पदम्. यस Shall I read? यस मैत्रेय उवाच निशम्यात्मभुवा गीतं कारणं शङ्कयोजिताः ततः सर्वे न्यवर्तन्ते त्रिदिवाय दिवौकसः तिथिस्तु भर्तुरादेशात् अपत्यपरिशङ्किनी पूर्णे वर्षसते साध्वी पुत्रौ प्रसुषुवे यमौ उत्पाता बहवस्तत्र निपेतुज्जायमानयोः दिवि भुव्यन्तरिक्षे च लोकस्योरुभयावहाः सहाचला भुवश्चेलुः दिशः सर्वा प्रज्वलुः शूल्काश्चासनयः पेतुः हेतवश्चार्तिहेतवः वनौ वायुः सुदुस्पर्शः फूत्कारानीरयन्मुहुः उन्मूलयन्नगपतीन् वात्यानीको रजोध्वजः उद्धसत्तटिदम्भोधघटया नष्टभागणे व्योम्नि प्रविष्टतमसा न स्मव्यादृश्यते पदम्. थैंक यू राजम्मा राधा कृष्णन जी नेक्स्ट 6 verses 7 to 12 चुक्रोश विमनावार्भिः शुक्रोश विमनावार्धिः उदुर्मिक्हि क्षुद्भितोदरः उदूर्भिः क्षुभिदोदरः सोदपानाश्च सरितः सोदपानाश्च चरितः चुक्षुभुः शुष्कपङ्कजाः चुक्षुभुः शुष्कपङ्कजाः चुक्षुभुः शुष्क सोदपानाश्च सरितः चुक्षुभुः शुष्कपङ्कजाः मुहुः परिधयो भूवन्
मुहुः परिधयो भुवन् सराह्वो शशिसूर्ययोः सराङ्गो शशिसूर्ययोः सराह्वोः सराह्वो सराह्वोः सराह्वोः वोश् शशिसूर्ययोः सराह्वोः शशिसूर्ययोः सराह्वोः वोश् सराह्वोः वोश् सराह्वोः वोश् शशि yeah, because visarga shakara. yeah. सराह्वोः No. सराह्वोः So you're शशिसूर्ययोः doing a hof. I'm saying whoosh. Sara whoosh. It's not because it's not per varga, it's sh. So visarga will become sh. सराह्वोः शशि Sarah whoosh whoosh and not woof. सराह्वोः शशिसूर्ययोः Yes. Nirdhata rath nirhada. निर्धादारथ निर्हादा Nirghata. निर्धादारथ No, निर्हादा dhata. Not dhata. Dhata. निर्घादा Dhata, not dhata. ओके ओके निर्घादारथ निर्हादा विवरेभ्यः प्रजज्ञिरे विवरेभ्यः प्रजज्ञिरे अन्तर्ग्रामेषु मुखतः अन्तर्ग्रामेषु मुखतः वमन्त्यो वह्निमुल्बणम् वहन्त्यो वह्निमुल्बणम् वमन्त्यो वमन्त्यो वह्नि वमन्त्यो वह्निमुल्बणम् शृगालोलुकटङ्कारैः सृगालोलूकटङ्कारैः प्रणेदुरशिवं शिवाः प्रणेदुरशिवं शिवाः सङ्गीतवद्रोदनवत् the ending सङ्गीतभद्रोदनवत् उन्नमय्य शिरोधराम् उन्नमय्य शिरोधराम् व्यमुञ्चन् विविधा वाचः व्यमुञ्चन् विविधा वाचः ग्रामसिंहास्ततस्ततः ग्रामसिंहास्ततस्ततः हराश्च कर्कशैः क्षत्तः खराश्च करा खराश्च कर्कशैक्षतः कर्कशैः क्षत्तः खराश्च कर्कशैः क्षतः पुरैर्घ्नन्तो धरातलम् पुरैर्घ्नन्तो खुरैर्ग्रन्थो धरातलम् हार्काररभसा मत्ताः स्वार्काररभसा खा मत्ता खा not स्वा खार्काररभसा मत्ताः पर्यधावन्वरूथशः पर्यधावन्वरूथशः रुदन्तो रासभद्रस्ताः रुदन्तो रासभद्रस्ताः नीडादुदपतन् खगाः नीडादुदपतन् खगाः घोषेरण्ये च पशवः घोषेरण्ये च पशवः चकृन्मूत्रमकुर्वत शगृन्मूत्रमगुर्वत Yeah.
चुक्रोशविमनावर्धिः उदूभिः क्षुभिदोदर सोदपानाश्च सरितः चुक्षुभुः शुष्कपङ्कजा मुहुः परिधयो भुवन् सराह्वो शशिसूर्ययोः निर्घादा रथनिर्घादा विवरेभ्यः विवरेभ्यः प्रजज्ञिरे अन्तर्ग्रामेषु मुखतः वमन्त्यो वह्निमुल्बणम् सृगालोलूकडाङ्गारैः प्रणि प्रणेदुरशिवं शिवाः सङ्गीतवद्रोदनवत् उन्नमय्य शिरोधरां व्यमुञ्चन् विविधा वाचः ग्रामसिंहास्ततस्ततः खराश्च कर्कशैः क्षतः खुरैर्घ्रान्तो दरातलम् कार्काररभसा मत्ताः पर्यधावन्वरूधशः रुदन्तो रासभद्रस्ताः नीडादुदपतन् खगाः घोषेरण्ये च पशवः शगृन्मूत्रमगुर्वत. Thank you, Radhakrishnan ji. Lalit Rama. Continue for next 6. गावोऽत्र सन्नसृग्दोहाः गावोऽत्र सन्नसृग्दोहाः तोयदाः पूयवर्षिणः तोयदाः पूयवर्षिणः व्यरुदन् देवलिङ्गानि व्यरुदन् देवलिङ्गानि द्रुमाः पेतुर्विनानिलम् द्रुमाः पेतुर्विनानिलम् ग्रहान् पुण्यतमानन्ये ग्रहान् पुण्यतमानन्ये भगणांश्चापि दीपिताः भगणांश्चापि दीपिताः अतिचेरुर्वक्रगत्याः अतिचेरुर्वक्रगत्या अतिचेरुर्वक्रगत्या युयुधुश्च परस्परम् युयुधुश्च परस्परम् दृष्टान्यांश्च महोत्पातान् हलन्तन दृष्ट्वान्यांश्च महोत्पातान् अत तत्त्वविदः प्रजाः अत तत्त्वविदः प्रजाः ब्रह्मपुत्रान् ऋते भीता ब्रह्मपुत्रान् ऋते भीता मेनिरे विश्वसम्प्लवम् मेनिरे विश्वसम्प्लवम् तावादिदैत्यो सहसा तावादिदैत्यौ सहसा व्यज्यमानात्मपौरुषौ व्यज्यमानात्मपौरुषौ ववृधाते श्मसारेण ववृधाते श्मसारेण कायेनाद्रिपति इव कायेनाद्रिपति इव दिवि स्पृशौ हेमकिरीटकोटिभिः दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ स्फुरदङ्गदाभुजौ निरुद्धकाष्ठौ स्फुरदङ्गदाभुजौ गाङ्कम्पयन्तौ चरणैः पदे पदे गाङ्कम्पयन्तौ चरणैः पदे पदे कट्यासु काञ्च्यार्कमतीत्यतस्थुः
कट्यासु काञ्च्यार्कमतीत्य तस्थतुः तस्थतुः, correct. I said something different. सुकाञ्च्यार्कमतीत्य तस्थुः, तस्थतुः. कट्यासु सुकाञ्च्यार्कमतीत्य तस्थतुः. Yeah. कट्यासु काञ्चार्कमतीत्य तस्थतुः प्रजापतिर्नाम तयोरकार्षीत्. प्रजापतिर्नाम तयोरकार्षीत् यः प्राक् स्वदेहाद्यमयोरजायत. यः प्राक् स्वदेहाद्यमयोरजायत तं वै हिरण्यकशिपुं विदुः प्रजायम्. तं वै हिरण्यकशिपो विदुः प्रजायम् तं हिरण्याक्षमसूतसाग्रतः. तं हिरण्याक्षमसूतसाग्रतः गावोऽत्र सन्नसृग्दोहाः गावोऽत्र सन्नसृग्दोहाः तोयदाः पूयवर्षिणः व्यरुन्धन्ते वलिङ्गानि द्रुमाः पेतुर्विनानिलम् ग्रहान् पुण्यतमानन्ये भगनाश्चापि दीपिताः अतिचेरुर्वक्रगत्या युयुधुश्च परस्परं दृष्ट्वांशमहोत्पातान् तत्तत्त्वविदः प्रजाः दृष्ट्वान्यांशमहोत्पातान् तत्तत्त्वविदः प्रजाः अतत्तत्त्ववित्. अतत्तत्त्वविदः प्रजाः ब्रह्मपुत्रानृते भीता मेनिरे विश्वसम्प्लवम् तावादिदैत्यौ सहसा व्यज्यमानात्मपौरुषौ ववृधाते श्मसारेण कायेनाद्रिपतीव दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ स्फुरदङ्गदा भुजौ काङ्कम्पयन्तौ चरणैः पदे पदे कट्या सुकाञ्च्यार्कमतीत्य तस्थतुः प्रजापतिर्नाम तयोरकार्षीत् यः प्राक् स्वदेहाद्यमयोरजायत तं वै हिरण्यकशिपुं विदुः प्रजायम् तं वै हिरण्यकशिपुं विदुः प्रजायम् तं हिरण्याक्षमसूतसाग्रतः Thank you, Lalitama. Next 6 verses. Padmaji. चक्रे हिरण्यकशिपुः. चक्रे हिरण्यकशिपुः दोर्भ्यां ब्रह्मवरेण च. दौर्भ्यां ब्रह्मवरेण च वशे सपालान् लोकां स्त्रीम्. वशे सपालाल्लोकां स्त्रीम् अकुतो मृत्युरुद्धतः. अकुतो मृत्युरुद्धतः हिरण्याक्षोऽनुजस्तस्य. हिरण्याक्षोऽनुजस्तस्य प्रियः प्रीतिकृदन्वहम्. प्रियः प्रीतिकृदन्वहम् गदापाणिर्दिवं यातः. गदापाणिर्दिवं यातः युयुत्सुर्मृगयन्त्रणम्. युयुत्सुर्मृगयन्द्रणम् तं वीक्ष्य दुःसहजवम्. तं वीक्ष्य दुःसहजवम् रणत्काञ्चननूपुरम्. रणत्काञ्चननूपुरम् वैजयन्त्यास्रजाजुष्टम्. वैजयन्त्यासृजाजुष्टम् अंसन्यस्तमहागदम्. औसन्यस्तमहागदम् मनोवीर्यवरोत्सिक्तम्.
मनोवीर्यवरोत्सिक्तम् असृण्यमकुतो भयम् असृण्यमकुतो भयम् भीतानि लिल्लिरे देवाः भीतानिलिल्यरे देवाः तार्क्ष्यत्रस्ता इवाहयः तार्क्ष्यत्रस्ता इवाहयः तवैति रोहितान् दृष्ट्वा स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् महसा स्वेन दैत्यराट् सेन्द्रान् देवगणान् क्षीबान् इन्द्रान् देवगणान् क्षीबान् अपश्यन्द्यनदद्भृशम् अपश्यन् व्यनदद्भृशम् ततो निवृत्तः क्रीडिष्यन् ततो निवृत्तः क्रीडिष्यन् गम्भीरं भीमनिस्वनम् गम्भीरं भीमनिस्वनम् विजगाहे महासत्त्वः विजगाहे महासत्त्वः वार्धिमत्त इव द्विपः वार्धिमत्त इव द्विपः चक्रे हिरण्यकशिपुः दौर्भ्यां ब्रह्मवरेण च वशे सम्पाल् लोकांस्त्रीम् अकुतो रुद्धतः हिरण्याक्षोऽनुजस्तस्य प्रियः प्रीतिकृदन्वहम् गद्दापाणिर्दिवं यातः युयुत्सुर्मृगयन्त्रणम् तं वीक्ष्य दुःसहजवं रणकाञ्चननूपुरं वैजयन्त्या सृजा दृष्टम् असन्न्यस्तमहागदम् मनोवीर्यवरोत्सिक्तम् असृण्यमकुतो भयम् भीतानिलिल्यिरे देवाः तार्क्ष्यत्रस्ता इवाहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् सेन्द्रान् देवगणान् क्षीबान् अपश्यन् व्यनदद्भृशम् ततो निवृत्तः क्रीडिष्यन् गम्भीरं भीमनिस्वनम् विजगाहे महासत्त्वः वाधिमत्त इव द्विपः. Thank you, Padmaji, Lataji. तस्मिन् प्रविष्टे वरुणस्य सैनिकाः तस्मिन् प्रविष्टे वरुणस्य सैनिकाः यादो गणाः सन्नधियः साध्वसाः यादो गणाः सन्नधियः साध्वसाः अहन्यमाना अपि तस्य वर्चसा अहन्यमाना अपि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः प्रदर्शिता दूरतरं प्रदुर्द्रुवुः दुद्रुवुः प्रदर्शिता दूरतरं प्रदुद्रुवुः. करेक्ट सवर्षपूगानुदधौ महाबलः सवर्षपूगानुदधौ महाबलः चरन्महोर्मीं श्वसनेरितान्मुहुः चरन्महोर्मीन्श्वसनेरितान्मुहुः मौर्व्याभिजघ्ने गदया विभावरीम् मौर्म्याभिजघ्ने गदया विभावरीम् विभावरी मासे दिवांस मौर्व्याभिजघ्ने गदया विभावरी मासे दिवांस्तात पुरीं प्रचेतसः. Continuous, is it? Yes, yes. Okay.
मौर्व्याभिजघ्ने गदया विभावरी मासे दिवांस्तात् पुरीं प्रचेतसः तात full. ओके मौर्व्याभिजघ्ने गदया विभावरी मासे दिवांस्तात पुरीं प्रचेतसः तत्रोपलभ्यासुरलोकपालकम् तत्रोपलभ्यासुरलोकपालकम् यादो गणानां वृषभं प्रचेतसम् यादो गणानां वृषभं प्रचेतसम् स्मयन्त्रलब्धुं प्रणिपत्य नीचवत् ending. स्मयन् प्रलब्धुं प्रणिपत्य नीचवत् जगाद मे देह्यधिराजसंयुगम् जगाद मे देह्यधिराजसंयुगम् ओके त्वल्लोकपालोऽधिपतिर्बृहच्छ्रवा त्वल्लोकपालोऽधिपतिर्बृहच्छ्रवा वीर्यापहो दुर्मदवीरमानिनाम् वीर्यापहो दुर्मदवीरमानिनाम् विजित्य लोकेऽखिलदैत्यदानवान् विजित्य लोकेऽखिल दैत्यदानवान् यद्राजसूयेन पुरायजत्प्रभो यद्राजसूयेन पुरायजत्प्रभो पुरायजत् स एवमुत्सिक्तमदेन विद्विषा स एवमुत्सिक्तमदेन विद्विषा दृढं प्रलब्धो भगवानपाम्पतिः दृढं प्रलब्धो भगवान् पाम्पतिः रोषं समुत्थं शमयन् स्वया धिया रोषं समुत्थं शमयन् स्वया धिया व्यवोचदङ्गोपशमं गता वयम् व्यवोचदङ्गोपशमं गता वयम् पश्यामि नान्यं पुरुषात् पुरातनात् पश्यामि नान्यं पुरुषात् पुरातनात् यः संयुगे त्वां रणमार्गकोविदम् यः संयुगे त्वां रणमार्गकोविदम् आराधयष्यत्यसुरर्षभेहितम् आराधयिष्यत्यसुरर्षभेहितम् मनस्विनोऽयं गृणते भवादृशाः मनस्विनोऽयं गृणते भवादृशाः तं वीरमारादभिपद्य विस्मयः तं वीरमारादभिपद्य विस्मयः शयिष्यसे वीरशयेष्वभिर्वृतः चयिष्यसे वीरशयेष्वभिर्वृतः यस्त्वद्विधानामसतां प्रशान्तये यस्त्वद्विधानामसतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया रूपाणि धत्ते सदनुग्रहेच्छया ॐ तत्सत् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे इति श्रीभागवते महापुराणे पारमहंस्यां पारमहंस्यां संहितायां तृतीयस्कन्धे तृतीयस्कन्धे हिरण्याक्षदिग्विजये हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः हरि ओम् तत्सत् सप्तदशोऽध्यायः हरि ओम् तत्सत् तस्मिन् प्रविष्टे वरुणस्य सैनिकाः यादो गणाः सन्नधियः साध्वसाः अहन्यमानापि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः
सवर्षपूगानुदधौ महाबलः चरन्महोर्मीश्वसनेरितान्मुहुः मौर्याभिजघ्ने गदया विभावरे मासे दिवांस्तात पुरीं प्रचेतसः तत्रोपलभ्यासुरलोकपालकं यादो गणानां वृषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्य नीचवत् जगादमे देह्यधिराजसंयुगम् त्वल्लोकपालोऽधिपतिर्बृहच्छ्रवाः वीर्यापहो दुर्मदवीरमानिनां विजित्य लोकेऽखिलदैत्यदानवान् यद्राजसूयेन पुरा यजत्प्रभो स एव मुत्सिक्तमदेन विद्विषा दृढं प्रलब्धो भगवान् पाम्पतिः रोषं समुत्थं शमयन् स्वया धिया व्यवोच्चदङ्गोपशमं गता वयं पश्यामि नान्यं पुरुषात् पुरातनात् यः संयुगे त्वां रणमार्गकोविदम् आराधयिष्यत्यसुरर्षभेहितम् मनस्विनोऽयं गृणते भवादृशाः तं वीरमारादभिपद्य विस्मयः शयिष्यसे वीरशयेष्वभिर्वृतः यस्त्वद्विधानामसतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः हरि ओम् तत्सत् Thank you, Lataji. Now let's see the meaning. Maitreya continued. The gods were rid of fear on hearing the cause as explained by Brahma, and then they all returned to heaven. As for Diti, that virtuous lady had been very apprehensive of trouble to the gods from the children ever since her husband predicted the same and brought forth 2 twin sons after full 100 years. Even at the hour of their birth in that hermitage, many an evil portent which foreboded a great calamity to the world occurred in heaven and on earth, as well as in the space between these 2 regions. Parts of the globe shook along with the mountains. All the quarters appeared to be on fire. Meteors and thunderbolts descended on earth, and comets portending grief appeared. There blew winds which were most uninviting to the touch, hissing again and again and uprooting gigantic trees. They had storm for their army and clouds of dust for their ensigns. The luminaries in the heavens, having been screened by masses of clouds in which lightning sometimes flashed as though laughing, darkness reigned everywhere so that nothing could be seen anywhere. The ocean, with its high waves, wailed aloud as if stricken with sorrow, and there was commotion among the creatures inhabiting its bowels. The rivers and lakes, etc., were also agitated, and their lotuses withered. Misty halos appeared around the sun and the moon during solar and lunar eclipses again and again. Claps of thunder were heard, and sounds like that of rattling chariots emerged from mountain caves. In the interior of villages, she-jackals yelled portentously, vomiting a strong fire from their mouth, and jackals and owls also joined them with their cries. Raising their necks, dogs uttered here and there various cries in the manner now of singing and now of wailing, and donkeys in rut ran hither and thither in herds, striking the earth, O Vidura, with their hard hoofs and wily braying. Frightened with the donkeys, birds flew shrieking out of their nests, while cattle in the cow pens as well as in the woods passed dung and urinated.
Cows yielded blood in place of milk from terror. Clouds rained pus. The images of gods shed tears, and trees fell down without a blast. Ominous planets shone brighter and surpassed the auspicious ones, as well as a number of lunar mansions, and taking a seemingly retrograde course, many came into conflict with another. Noticing these and other such mighty portents of an evil type, people other than the sons of Brahma were seized with the fear, inasmuch as they did not know the secret of these portents and thought that the dissolution of the universe was at hand. The two earliest Daityas soon revealed their prowess, and with their steel-like frames grew into the size of two huge mountains, kissing the sky with the crests of their gold crowns, screening the quarters and shaking the earth with their footfall at every step, and their arms adorned with brilliant bracelets, they stood eclipsing the sun by their waist, which was surrounded with an excellent girdle. Kashyapa gave them names of the two twin brothers. The people came to know the one who descended from his loins first by the name of Hiranyakashipu, while he whom Diti brought forth first was known as Hiranyaksha. Fearing death at the hands of none by virtue of a boon got from Brahma, Hiranyakashipu was puffed up with pride and brought under his sway by his arms all the three spears, along with their guardian deities. His beloved younger brother Hiranyaksha, who always tried to please him and was very fond of war, once went up to heaven, mace in hand, seeking combat. His tempo was difficult to resist. He had anklets of gold tinkling about his feet. Adorned with Vaijayanti garland, he rested his huge mace on one of his shoulders. His strength of mind and body, as well as the boon conferred on him by Brahma, had puffed him up. He feared death at the hands of none, and there was no check on him. The gods, therefore, were seized with fear at his very sight and hid themselves, even as snakes hide themselves from fear of Garuda. The chief of the Daityas saw that they had vanished before his might and roared aloud on not finding Indra and other gods that had been intoxicated with power. Having returned there from the mighty Daitya, like an elephant in rut, dived into the deep ocean, which was terribly roaring just for the sake of sport. On his entering the ocean, the aquatic creatures forming the host of Varuna, the god presiding over the waters, were distracted with fear and ran away too far, scared by his splendor, without his dealing a blow. Moving about in the ocean of very many years, the mighty Hiranyaksha smote the gigantic waves, tossed by the winds with his iron mace, again and again, and reached Vibhavari, the capital of Varuna. Oh dear Vidura. Seeing Pracheta, the guardian of Patala, and the lord of the aquatic creatures there, he fell at the latter's feet like a low man to make fun of him, and said with a smile, "Give me battle, O supreme lord. You are the guardian of whole spear and ruler of wide fame, and have crushed the mighty of arrogant and conceited warriors. Nay, having conquered all the Daityas and Danavas in the world, you once performed a Rajasuya sacrifice, my lord. Thus wantonly mocked by an enemy whose vanity knew no bounds, the worshipful lord of waters waxed angry, but he managed to curb the anger that had sprung in him by dint of his reason, and replied, "O dear one, we have desisted from warfare. I don't see anyone else than the most ancient person who will give satisfaction in battle to you.
who are so skilled in the ways of war. Therefore, O chief of the Asuras, approach him, whom even heroes like you mention with praise. On reaching him, you will be rid of your pride at once and will lie down on the field of battle surrounded by dogs. It is in order to exterminate wicked fellows like you and to show his grace to the virtuous that he assumes various forms from time to time. Thus ends the 17th discourse, forming part of the story of Hiranyaksha's conquest on the four quarters in Book 3 of great and glorious Bhagavad Purana, otherwise known as Paramahamsa Samhita. And God, what a description this like the signs, the omens, the bad omen before he was born. We have 5 minutes. I think I can read quickly and complete the chapter, or we want to do it next week, the Paraya. You can do the Parayana now. We can do it. Yes, let's do it. Yeah, it's only 10 8. अथ सप्तदशोऽध्यायः मैत्रेय उवाच निशम्यात्मभुवा गीतं कारणं शङ्कयोज्झिताः ततः सर्वे न्यवर्तन्ते त्रिदेवाय दिवौकसः दितिस्तु भर्तुरादेशात् अपत्यपरिशङ्किनी पूर्णे वर्षशते साध्वी पुत्रौ प्रसुषुवे यमौ उत्पाता बहवस्तत्र निपेतुर्जायमानयोः दिवि भुव्यन्तरिक्षे च लोकस्योरुभयावहाः सहाचला भुवश्चेलुः दिशः सर्वाः प्रज्वलुः सोल्काश्चाशनयः पेतुः केतवश्चार्तिहेतवः ववौ वायुसुदुस्पर्शः हुत्कारानीरयन्मुहुः उन्मूलयन्नगपतीम् वात्यानीकोरजोध्वजः उद्धसत्तडिदम्भोदघटया नष्टभागणे व्योम्नि प्रविष्टतमसा न स्म व्यादृश्यते पदम् चुक्रोश विमनावार्भिः उदुर्मिः क्षुभितोदरः सोदपानाश्च सरितः चक्षुभुः शुष्कपङ्कजाः मुहुः परिधयो भूवन् सरः वोः शशिसूर्ययोः निर्घाता रथनिर्ह्रादा विवरेभ्यः प्रजत्मिरे अन्तर्ग्रामेषु मुखतः वमन्त्यो वह्निमुल्बणम् सृगालोलुकटङ्कारैः प्रणेदुरशिवं शिवाः सङ्गीतवद्रोदनवत् उन्नमय्य शिरोधरा व्यमुञ्चन् विविधा वाचः ग्रामसिंहास्ततस्ततः हराशकर्कशैः क्षत्तः हर मीन्स् डोङ्की पुरैर्घ्नन्तोधरातलम् हार्कारभसामत्ताः पर्यधावन् वरूथशः रुदन्तो रासभत्रस्ताः नीडादुदपतन् खगाः. Khara is donkey, khaga is bird. घोषेरण्ये च पशवः शक्रुन्मूत्रमकुर्वत गावोऽत्र सन्नसृग्दोहाः तोयदाः पूयवर्षिणः. पूय means pus, वर्षिणः, the rain of pus. व्यरुदन् देवलिङ्गानि द्रुमाः पेतुर्विनानिलम् ग्रहान् पुण्यतमानन्ये भगणांश्चापि दीपिताः अतिचेरुर्वक्रगत्या युयुधुश्च परस्परम् दृष्टान्यांशमहोत्पातान् अतत्तत्त्वविदः प्रजाः ब्रह्मपुत्रामृते भीताः. भीताः we should give visarga over there. We have not chanted it, but we should give. मेनिरे विश्वसम्प्लवन्. Please write visarga in that. तावादिदैत्यो सहसा व्यज्यमानात्मपौरुषौ ववृधाते श्मसारेण कायेनाद्रिपति इव दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ स्फुरदङ्गदाभुजौ गाङ्कम्पयन्तौ चरणैः पदे पदे कट्यासु काञ्च्यार्कमतीत्यतस्थतुः प्रजापतिर्नाम तयोरकार्षीत्
यः प्राक् स्वदेहाद्यमयोरजायत तं वै हिरण्यकशिपुं विदुः प्रजायम् तं हिरण्याक्षमसूतसाग्रतः चक्रे हिरण्यकशिपुः दोर्भ्यां ब्रह्मवरेण च वशे सपालान् लोकां स्त्रीन् अकुतो मृत्युरुद्धतः हिरण्याक्षोऽनुजस्तस्य प्रियः प्रीतिकृदन्वहम् गदापाणिर्दिवै प्रीतिकृदन्वहं गदापाणिर्दिवै यातः युत्सुर्मृगयन्द्रणं तं वीक्ष्य दुःसहजवं रणत्काञ्चननूपुरं वैजयन्त्यास्रजाजुष्टम् अंसन्न्यस्तमहागदं मनोवीर्यवरोत्सिक्तम् असृण्यमकुतो भयं भीतानि लिल्लिरे देवाः तार्क्षत्रस्ता इवाहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् सेन्द्रान् देवगणान् क्षीमान् अपश्यन् व्यनदद्भृशं ततो निवृत्तः क्रीडिष्यन् गम्भीरं भीमनिस्वनं विजगाहे महासत्त्वः वार्धिमप्त इव द्विपः तस्मिन् प्रविष्टे वरुणस्य सैनिकाः यादौ गणाः सन्नधियः साध्वसाः अहन्यमाना अपि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः स वै सवर्षपूगानुदधौ महाबलः चरन्महोर्मीन् श्वसनेरितान् मुहुः मौर्व्याभिजघ्ने गदया विभावरी मासे दिवांस्तात पुरीं प्रचेतसः तत्रोपलभ्यासुरलोकपालकं यादो गणानां वृषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्य नीचवत् जगादमे देह्यधिराज संयुगं त्वं लोकपालोऽधिपतिर्बृहच्छ्रवाः Visarga we should give over there. We had not given while chanting. Viryapaho durmadaveeramanina vijitya loke khila daitya danavan yadrajasuyena purajayat prabho saevamutsiktamadeena vidvisha दृढं प्रलब्धो भगवानपां पतिः रोषं समुत्थं शमयन् स्वया धिया व्यवोचदङ्गोपशमङ्गता वयं पश्यामि नान्यं पुरुषात् पुरातनात् यः संयुगे त्वां रणमार्गकोविदम् आराधयिष्यत्यसुरर्षभेहितं मनस्विनो यं गृणते भवादृशाः तं वीरमारादभिपद्य विस्मयः शयिष्यसे वीरशयेष्वभिर्वृतः यस्त्वद्विधानाम सतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते. Immense Krupa, we have completed the Parayan. Let's leave it for daily Gita. We have 1 minute wait over there. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Krishnarpanamastu. Everyone, thank you for joining. Thank We you. join Thank next you, week. Thank you, Ashadi. Thank you, Thank Ashadi. you. Thank Thank you. Thank you. Hari